गणपति का ध्यान करिए। गणपति ध्यानम श्रीमन महागणाधिपते नमः, लक्ष्मी नारायणाभ्यां नमः, उमा महेशाभ्यां नमः, सची पुरंदराभ्यां नमः, मातृपितृचरणकमलेभ्यो नमः, इष्ट देवताभ्यो नमः, कुल देवताभ्यो नमः, ग्राम देवताभ्यो नमः, स्थान देवताभ्यो नमः, वासु देवताभ्यो नमः, वाणी हिरण्यगर्भाभ्यां नमः, सची पुरंदराभ्यां नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। तत्रादु गणपतिं प्रार्थयेत। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च भक्तो विनाशो विनायक धूम्रकेतुर्णाध्यक्षो बालचन्द्रो जान्न द्वादशैतादिनामानि अपठैच्छुनादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। लाभस्तेषां जयस्तेषां कृतस्तेषां पराजय येषामिन्दीवरश्यामोदयस्तोऽपि जनार्दन। अभीप्सितार्थसिद्ध्यर्थं पूजितोऽयं सुरासुरैः सर्व विघ्न हरस्तस्मै गणाधिपते नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदां सर्वकार्येषु नास्ति तेषां मङ्गलं येषां मध्यस्थो भगवान् मङ्गलायस्तनो हरिः। सदैव लग्नं सिद्धं तदैव ताराबलं चन्द्रबलं तदैव विद्याबलं देवबलं तदैव लक्ष्मीपते ते स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिध्रुवामीति मतिर्मा। सर्वेष्वानब्धकार्येषु त्रयस्त्रीं भुवनेश्वरा देवादसन्तनः सिद्धिं ब्रह्मैशानुजनार्दन। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सिद्धिदः। तां विघ्नसत्तदलनेति सुन्दरेति भक्तप्रियेति सुखदेति वरप्रदेति विद्याप्रदेतु हरेति च स्तुवन्तीं तेभ्यो गणेश वरदौ भवन्ति। अनयां पूज्यां साङ्गाय परिवाराय सायुधाय सशक्तिकाय सिद्धि महागणपतिम् आवाहनं प्रार्थयेत। तत्रादौ शिखाबंधनं चोटी गांठ लगाइए। मानस्तोगित नये मानो आखिमानो गोखुमानो अश्वे खुलिखा मानो वा पूर्वाय तो स्वानुसार शिखाबंधनान पूर्व तिलकम कृत्वा अपने हाथ से अपने लाट पर तिलक करिए। नमो शनन्ताय सहस्रमूर्तये सहस्रपादाक्षरोरुभावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि उदाहरणे नमः। अग्निगन्धां पान्तु। तत्रादौ सां पुरुषामि तुषां संकल्पं कुर्यात्। दाहिने हाथ में जल लेकर के संकल्प करिए। ओम विष्णु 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 भारतवर्षे भरतखंडे जम्बूद्वीपे शालिवंशाके बौद्धावतारे समते समत्मिको समता 2003 फाल्गुन मासे शुक्लपक्षे त्रयोदश्यायां भृगुवासरे दिवसे तां पुरुष्यां हेतुस्वानं सकृते कल्याणतां सा दीर्घौ अथोस्वानं सकृते कल्याणतां मम शिष्यत्वं वा पूर्वादि धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थं सा गुरुत्वं पूर्वासां हेतुस्वानं मम देह प्राण चक्षु श्रोत घ्राण जिह्वा रोम प्रतिरोम समर्पयामि तां पूर्णत्व प्राप्ताय निमित्तं मम वचन कर्म शुद्धतां पवित्रताय एतस्वानं जिह्वा पवित्रताय देह पवित्रताय नेत्र पवित्रताय सां पूर्णनाशिका पवित्रताय मुखे पवित्रताय मम वचन कार्य सिद्धि पवित्रताय मम उदर पवित्राय समस्त शरीर शरीरं पवित्रताय पूर्णत्व प्राप्ता निमित्तं मम जरा व्याधि जरा रोग मृत्यु परित्यागार्थं ता एतस्वानं मन वचन करुणां शुद्धताय पूर्ण गुरु चरणारविन्दे एतस्वानं मम शरीर भौतिक भौतिकपूर्वार्थं पार्थत्वं देहत्वं विसर्जयामि तां पुनः प्राप्ता निमित्तं सब गुरु पूजनं च मां करिष्ये। जल छोड़ दीजिए। यज्ञोपवीतं धारयामि नमः। ऐसा मानिए आप यज्ञोपवीत धारण कर रहे हैं। यज्ञोपवीतमिति परमेश्वरी लिंगोक्ता देवता यज्ञधारणे विनियोगः। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्मग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्ते जगतां ते नोपनहीयामि। गले में यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्मग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्ते जगतां ते नोपनहीयामि। जिसने यज्ञोपवीत नहीं पहना हो वो आज की तारीख में धारण कर ले। सभी यज्ञोपवीत पहने हुए रहे ब्राह्मण हैं आप सभी। युगधारणान्ते सा पुरुषाम् एतोस्मानं सा गुरुं प्रार्थयेत। ताम् एतोस्मानं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुचरणकमलेभ्यो नमः। ध्यानमूलं गुरुमूर्तिर्पूजामूलं गुरुपदं मन्त्रमूलं गुरुवाक्यं मोक्षमूलं गुरुकृपा। मूकं करोति वाचालं पङ्गुलं यदे गिरिं यत्कृपातु वन्दे परमानन्दमाधवं साक्षात् गुरु आवाहयामि स्थापयामि नमः। तत्रादु कलश स्थापयामि नमः। कलश को स्थापन करिए। कलश के नीचे चावल रखिए थोड़े से। आज के कलशम भैया त्वाविशन्तुन्दवा पुनरूर्जा निवृतश्मशान सहस्रं दक्षोरुधारा पशुपति पुनर्मा विशताद्रैः कलश स्थापनम। कलश स्थापनान्ते कलशस्य आजोड्य कलशस्य मुखे विष्णु, कंठे रुद्र समासदा, मूले तस्य स्थो ब्रह्मा, मध्ये मातृ, कुक्षो तु सागरा सर्वै सप्तद्वीप वसुंधरा, ऋग्वेदो यजुर्वेद सामवेदो यजुर्ण ब्रह्मवाक्सान्त्यमनन्तें सत्रान् कलश स्थापनाय नमः। कलशान्ते नारिकेलम स्थापयामि नमः। नाल के ऊपर कुमकुम का तिलक करिए। ये नारियल को हाथ में ले लीजिए, उसके ऊपर स्वस्तिक बनाइए। तत्रादो पूर्ण गणपतिम शिवा चतुर्विध पुरुषार्थम धर्म अर्थ काम मोक्ष प्राप्ता निमित्तम ताम नारिकेल मम रूपेण नारियल एतस्मान् स्थापयामि नमः। पुरुषार्थम प्रतिम स्थापयामि नमः। तत्रादो पत्रावलिम स्थापयामि नमः। अंदर जो पत्ते हैं पीपल के दूसरे हो आज कलशम मय्यात् पावशन्तं द्वा पुनरुर्जा निवृत्त श्मशान सहसं दक्षोरुधारा परस्पति पुनर्मास्ताद्रैः। तत्रादो कलश चतुर्मुखे ब्रह्मां स्थापयामि नमः। इसके चारों तरफ चार बिंदियां लगाइए कलश के। ओम ब्रह्म जिज्ञानम ब्रह्म पुरुषात् विशीमत स्वरुचो वेदनाव स्वविज्ञा उपमा सृष्टा सतस्सजो नियम सतस्सैव। पूर्वे ऋग्वेदाय नमः। तत्रादो एतोस्मानम् उत्तरे यजुर्वेदाय नमः। दक्षिणे सामवेदाय नमः। पश्चिमे अथर्ववेदाय नमः। तत्रादो पाम पते कृणात् पुरातन चतुर्वेद पुरुषात् स्थापयामि नमः। तत्रादो कलशे जलम स्थापयामि नमः। कलश के अंदर थोड़ा जल आचमनी भर करके जल डाल दीजिए। गंगे चैमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधि कुरु। ब्रह्माण्डोदर तीर्थानि करे स्पष्टान्तिर्वे तेन सत्येन मे देवी तीर्थं देहि दिवाकरो। पुष्कराद्यान् तीर्थानि सर्वै समुद्रा शर्त तीर्थानि जलदान्दा आयान्तो मम शान्त्यर्थं दुर्दक्ष्यकारका। मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव, अतिथि देवो भव, सर्वेभ्यो देवेभ्यो नमो नमः। तत्रादो जल समस्त शिष्यतां शुद्धताय पवित्राभ्यम समर्पयेत। पुष्प से कलश से जल लेकर के सब शिष्यों पर जल छिड़के, नारियल को नीचे रख दीजिए। ओम अपवित्र पवित्रो वा सर्वावस्थांगतो वा या स्मरेत् पुंडरीकाक्षं स्वाह्याभ्यं तुहे। ओम पवित्रात्मां सा पूर्वा एतोस्मानं सा मम मन वचन कर्मणां शुद्धाय समस्त शरीर देह पात समस्त पाप ताप क्षय दोष निवारणार्थम पूर्व जन्म कृत दोष निवारणार्थम ये जन्म कृत दोष निवारणार्थम पूर्व शुद्धताय पवित्रताय सायतोस्मानं गंगे च सप्त समुद्रां पुरीता पुरायतोस्मानं समस्त सपूर्वाय तस्मानं कृते कल्याणतम समस्त देवताभ्यो एतोस्मानं मम शरीर समस्त क्षय दोष निवारणार्थम सर्व रोग दोष निवारणार्थम सर्व पाप ताप त्रय भौतिक तामसिक ताप पुरुषार्थम सातभ्यम इदं पवित्रं स्थापयामि नमः। पुनः कलशं स्थापयामि नमः। दीपम प्रज्वलितः, दीप को कुमकुम से पूजा, जल से पूजा नहीं होती है दीप की, केवल कुमकुम से ही पूजा होती है। बहु दीपत्वम सूर्य रूप अंधकार निवारक मम दीप प्रज्वलित हृदयं पविपूर्णताम मम हृदये पूर्ण सूर्यं स्थापयामि नमः। अक्षतं समर्पयामि नमः। ओम अक्षन्नमे मंत्र प्रियाम अधुगत अस्तो खत स्वभान्वो विप्रान् विष्ठयां प्रियोजान् अन्तेरि अक्षतं समर्पयामि नमः। अक्षतान्ते सूर्यरूपेण दीपं पुष्पं समर्पयामि नमः। सुमाल्यानि सुगन्धीनि मालित्यादीनि भो मया तानि पूजार्थं पुष्पाणि पुष्पं समर्पयामि नमः। पुष्पान्तेकं कलशस्य पुष्पं समर्पयामि नमः। कलश के चारों तरफ चार पुष्प समर्पित करें। ब्रह्मां स्थापयामि नमः। ब्रह्मान्ते रुद्र स्थापयामि नमः। रुद्रास्ते विष्णु स्थापयामि नमः। विष्णुस्तां रुद्र स्थापयामि नमः। कलश मध्ये सर्वदेवेभ्यो आवाहयामि स्थापयामि नमः। तत्रादौ नैवेद्यं समर्पयामि नमः। किसी पत्ते पर नैवेद्य लेकर के कलश के सामने पत्ता पड़ा, बेलपत्र कलश के सामने और दीपक के सामने भी नैवेद्यम स्थापयामि नमः। जल लेकर के और नैवेद्य के सामने समर्पित करिए दोनों जगह। ओम नाभ्या आसीदंतरिक्षगुं शीष्णोर्द्योः समवतप्रभ्यां भूमिदशस्रोत्रान्ता लोकान् अकल्पयन् प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा भक्ष्य भोज्य लिज्य धेनुमुद्रां प्राणमुद्रां प्रदर्शय। तत्रादौ धूपं समर्पयामि नमः। कुमकुम से धूप का पूजन करें। दूरसि दूरधूर्वन्तं दूरतञ्जोस्मां दूरतं दूर्वाम देवानां मस्यै वन्नीतमग्गुंसुष्टतमं देवव्यूतं धूपं समर्पयामि। आज कलसंजाता पुरुषां धूपं स्नाधूपान्तेता एतोस्मानं मम समस्त शरीरे समस्त रोग निवारणार्थं धूपम् आग्रपयामि नमः। दीपं प्रज्वलयामि नमः। दीपं ता पूर्वाद स्वां दीपो तथा पूर्वातां धूप दीप समर्पयामि नमः। तत्रादु पुनः शरविदे परिपूर्णताय आचार्यं प्रार्थयेतः। आचार्य के तिलक करो, बैठो, तुम बैठ जाओ, ये तिलक करेगा। अंगूठे से और नीचे से ऊपर की ओर। ब्रह्म जिग्रानम ब्रह्मं पुरुषात् विषीमत सुरुचो वेनाव सबन्यापमा सृष्टा शतसजो निम शतचैव आचार्य स्थापयामि मा। तत्रादो अक्षतां समर्पयामि मा। ललाट पर अक्षत लगाइए। ओम अक्षन्नमी मंत प्रिया मधुकथा अस्तौ खत सुभानो विप्रानुषकं चावल अक्षतां समर्पयामि नमः। भो आचार्य रूपेण ब्रह्म रूपेण स्थापयामि गुरुत्व पूजनाञ्च तां करिष्यामि तां समर्पयेत। शिष्यत्व रूपेण सा तुभ्यं संप्रदेयमचितं भोज्योति पूर्णा सा तुभ्यं कल्याणतं दिव्यस्याथ स्वानं सा पूर्वा समस्त षोडश गुरुत्वं स्थापयामि नमः। आचार्य 16 चावल की ढेरी कलश के सामने 16, मैं बोलता रहूंगा, एक एक ढेरी निवेदन नीचे रख दीजिए। सर्वप्रथम गुरु ब्रह्मां स्थापयामि नमः। अब दूसरी ढेरी मां विश्वामित्रं स्थापयामि नमः। चैतन्यं गुरुं स्थापयामि नमः। पूर्वानिष्ठावस गुरुं स्थापयामि नमः। कपिञ्जलं गुरुं स्थापयामि नमः। तत्रादौ वसिष्ठं गुरुं स्थापयामि नमः। तत्रादौ आत्रेयमग्निं स्थापयामि नमः। तत्रादौ महापद्मायनं स्थापयामि नमः। तत्रादौ अग्निमूर्धाय गुरुं स्थापयामि नमः। दीर्घवस्थाय गुरु स्थापयामि नमः। चैतन्यं गुरुं स्थापयामि नमः। दीर्घो यश्याय गुरु स्थापयामि नमः। दीर्घसत्त्वां गुरुं स्थापयामि नमः। पूर्णत्वं गुरुं स्थापयामि नमः। ता एतोस्मानं सच्चिदानन्द गुरुं स्थापयामि नमः। एतोस्मानं ध्रुवनित्यं गुरुं स्थापयामि नमः। ओम तत्रादौ षोडशं गुरु निखिलेश्वरानन्दं गुरुं स्थापयामि नमः। तत्रादौ गुरु शङ्खलायां स्थापयामि नमः। जलस्नानं कुर्यात्। ओम पवित्रे सौ वैष्णव्यो सविता ब्रह्मातम ब्रह्मात्म अदितना गुरु आवायामि स्थापयामि नमः। तत्रादौ कृष्णादि पूर्वायतो स्वानं कुंकुम समर्पयामि नमः। ओम कुंकुमेन चंदनेन चंदनकर्पूणां सा पूर्वायतो स्वानं सा तुभ्यं इदमचितं भो ज्योति पूर्वा सा तुभ्यं समस्त गुरु ब्रह्मासम अदितना निखिलेश्वरानन्दान्तं गुरुम् आवायामि स्थापयामि नमः। समस्त शरीरे शुद्धताय पवित्रताय पूर्णत्व आत्म शुद्धि ऐक्य शुद्धि चैतन्य शुद्धि सर्व सिद्धि प्रदाय ताम आशीर्वादं पठेतः। दीर्घोषातुभ्यं निवेद्यं समर्पयामि नमः। ओम नाभ्यासीदन्तरिक्षं शीष्णोर्देवो समर्थव्यां भूमितः श्रोत्रान्तालोकाम् अग्रपन्न जलं प्रक्षेप। ओम ब्रह्मज्ञानं तापूर्वातुषं जलं समर्पयामि। पुष्पेणं सामस्मयाद। पुष्प की पंखुड़ियां सब पर डाल दीजिए। सुमाल्यानि सुगन्धीनि मालत्यादीनि विभो मया आदानि पूजार्थं पुष्पाणि पुष्पं समर्पयामि नमः। पुष्पान्ते धूपं दीपं नैवेद्यं ताम्बूलं प्रदक्षिणां समर्पयामि नमः। आज जोड़ दीजिए। यानि कानि च पापानि ज्ञाता अज्ञातकृतानि च तानि तानि नश्यन्ति प्रदक्षिणां पदे पदे। पापोऽहं पापकर्माहं पापात्मां पापसंभव त्राहि मां पुण्डरीकाक्ष सर्वपाप विनुत। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या तत्रादौ चतुर्मुखो ब्रह्मां पुनः स्थापयामि नमः। विष्णु स्थापयामि नमः। रुद्र स्थापयामि नमः। अग्नि स्थापयामि नमः। इन्द्र स्थापयामि नमः। चैतन्यं स्थापयामि नमः। दीर्घायुष्यं स्थापयामि नमः। सिद्धाश्रमं स्थापयामि नमः। सिद्धाश्रमेण स्थापयामि नमः। सिद्धाश्रम संस्थापित सर्व ऋषि मुनि गण गंधर्व यक्ष किन्नपुर स्थापयामि नमः। सर्वदे पापत्रय दोष निवारणार्थं ताम आशीर्वादं पठेत। यतोस्मान् सिद्धाश्रम ऋषि मुनि आशीर्वादं प्राप्तान्वितं स हस्तं तातुभ्यं सम्प्रदे। तत्रादौ पुनः निवेद्यां निवेद्यां पूर्वातुस्मानं पूर्णतां दीपं दीपान्ते अग्निं धूपं धूपान्ते कलशं कलशान्ते सर्वदे परिपूर्णताय संक्षिप्त षोडश गुरु आवायामि स्थापयामि नमः। तत्रादौ प्रार्थयेतः। आज उठ के समस्त 16 गुरुओं की जो परंपरा है उनको प्रार्थना करिए। सर्वं विदेत्वां परिपूर्णरूपं चैतन्यदेवं सिद्धाश्रमोऽयं गन्धर्वदेववदितां भवनेतनेवं। आशीर्वदं पूर्णमदेव तुल्यं सर्वोत्मनां सर्वविदं परेत्वं पूर्णात् परं पूर्णमदेव तुल्यं मम पवित्राय पवित्ररूपं मनस्तापं सवितं सदेय देहं पवित्रं चित्तं पवित्रं आत्मा पवित्रं ज्ञान पवित्रं सर्वं पवित्रं पवित्रास्वरूपं सर्वं गुरो पूर्ण पवित्र स्वरूपं तां स मम शरीरे सुमतशिष्येण पूर्ण मम न अक्षरं न बिंदुं न ध्यानं न ज्ञानं न चिन्त्यं न विचिन्त्यं एको हि शब्द एको हि रूप एको हि ब्रह्म एको हि चिन्त्यं गुरुं स्थापयामि गुरुरूपेण स्थापयामि नमः। पुनः अक्षतं हाथ नीचा लीजिए। अमुक अमुक गोत्रेभ्यो अमुक समाहं तां समस्त विसृजयेत ताम एक ही एकोत्मक गोत्रम एक ही नाम स्वाम निकेश्वरनांति साम निखिल ना गोत्रेभ्यो ताम समर्पयामि स्थापयामि नमः। इसमें कहा कि मेरे अलग अलग गोत्र हैं, अलग अलग नाम हैं, वे सब विसर्जन करके आज से अपने आप को निखिल रूप में समाहित कर रहा हूं। इसका तात्पर्य यह है। ताम पूर्ण आज्ञां परिपालयन्ते निखिलं गुरुदेवं आज्ञां परिपालयन्ताम् आज्ञां प्रदातुभ्यं समर्पयेत सा पूर्वातां साक्षात् गुरुं स्थापयामि नमः। गुरु के सामने पुष्प स्थापयामि, पुष्प स्थापन करें। अगर साक्षात गुरु हो तो साक्षात गुरु, नहीं तो उनके चित्र के सामने स्थापयामि। ओम पुष्पान्ते आसनं समर्पयामि। ओम आसनं वा एषा पूर्वा सा दीर्घोतोस्मानं सह कृते कल्याणत्वं सा चिन्तानि कल्याणत्वं पुष्पासने समर्पयामि नमः। पुष्पासने तां पूर्वा एतोस्मानं समस्त अक्षतेन आसनं समर्पयामि नमः। अक्षत से आचराय। ओम अक्षंता पूर्व आसनान्ते अर्घ्यं समर्पयामि नमः। एक चम्मच में जल, अक्षत और कुमकुम एक चम्मच में लेकर के अर्घ्य दीजिए। ओम अर्घो अर्घो अर्घ पवित्रे स्थौ वैष्णव्यो सवितवा प्रसवत्पुनाम छिद्रेण पवित्राण सा पूर्वा सा तव्यम अर्घ्यम गुरुदेवं साम अर्घ्यम समर्पयामि नमः। अर्घ्यांते पवित्रम स्थापयामि नमः। पुनः उसमें जल लेकर के और उनको 3 बार जल चढ़ाइए। पवित्रे सौ वैष्णव्यो सवित्र प्रसव उत्पुनाम निच्छिद्रेण पवित्राणाम पूर्वायतो स्वनं सकृतां पवित्र स्थानं कुर्यात् तां गुरुं प्रार्थयेत। गुरुत्वं रूपम् इह गच्छ इह मम मन्दिरे स्थापयामि तां ब्रह्मरूपाय विष्णुरूपाय स्वरूपाय रुद्ररूपाय स्वस्तिरूपाय इन्द्ररूपाय देवत्वरूपाय सिराजरूपाय जगद्रूपाय प्रतिष्ठारूपाय मम समस्त षोडश गुरुत्वं परम्परायां तां निखिलेश्वरानन्दान्ते सा एतो स्वानं परिपूर्णताय मम वचन मम मन मन कर्मणा मम शुद्धताय मम दोष द्रोह ताम चिंत्यम विचिंत्यम सर्वदे परित्याज्य ताम साक्षात गुरु आयामेता एतो स्वानं मम ताम बिंदु रूपेण ताम समुद्रवत स्वरूपेण ताम ये ब्रह्म ये रूप ये चिंत्य ये विचिंत्य मम समस्त प्राण चक्षु श्रोत्र समस्ताम देह रोमा रोमा प्रतिरोमा प्रतिरोमा चैतन्यम चैतन्यता भूभुवा स्वः महाजना तथा सत्यम सप्तलोक पवित्रेस्तु ताम बिंदु रूपेण ताम तो शिष्यत्व रूपेण आवायामि स्थापयामि। पुनः स्वाम सम्मुखो भव ताम आचार्यं शिष्यत्वं तिलकं कृत्वा। ओम स्वस्तेन्द्रो वृद्धस्वाहा स्नपूखा विषवेदा संसारक्षो वर्षणे मेहि शुष्णो बृहस्पति धातु कुंकुम सुमान्ते कुंकुमान्ते अक्षरं समर्पयामि न। ओम अक्षं नमे मनसा प्रिया मधुगता अस्तो कुतः स्वभानो विप्रानुष यावदेव अक्षं समर्पयामि नमः। अक्षान्ते स्ते माल्यात्म नैवेद्यं दातुं इदं समर्पयामि नमः। दीर्घो युक्त्वाय बलाय वचसे सुपजास्त्वाय सहस्रमथो जीव शब्दस्तम ताम दीर्घो साम पुष्पाणि तुभ्यं समर्पयेत। तत्रादौ गुरुचरणारविन्दे पूर्ण पूजनं च कुर्यात्। दक्षिणपदे स्थापयामि नमः। जलस्नानं समर्पयामि नमः। ओम वर्णस्योत्तम वर्मसि वारुणसिं भजनी स्थौ वर्णुष्य रेतसदन्यसि वर्णुष्य रेतसद्नमसि वर्णुष्य रेतसद्नमासीद वरुणगङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् स्निधि कुरु ब्रह्माण्डोदतीर्थानि करे स्पष्टान्तिर्वे तेन सत्येन मे देव तीर्थं देहि दिवाकर पुष्कराद्यानि शबै समुद्रा गङ्गे गङ्गा स्नानं समर्पयामि नमः। जलस्नानं समर्पयामि नमः। यमुना स्नानं समर्पयामि नमः। कृष्णा स्नानं समर्पयामि नमः। क्षिप्रा स्नानं समर्पयामि नमः। गोदावरी स्नानं समर्पयामि नमः। तां पूर्णयतुं सप्त नद्य समर्पयामि नमः। सप्त समुद्रे जलं प्रक्षेप तां चन्नाविन्दे पवित्रा स्थापयामि नमः। ओम पुनः पवित्ररूपेण स्थापयामि गङ्गारूपेण पवित्ररूपं पवित्रे सौ वैष्णव्यो सवित्रवा प्रसवोत्पुनामि चित्रेण पवित्रेण तां पवित्ररूपं स्थापयामि नमः। तत्रादुपयं पयस्नानं समर्पयामि नमः। दूध से स्नान कराइए। ओम पया पृथिव्यां पय उपरि कुपयो दिव्यन्तरिक्षे पयोरा पयस्वती प्रतिशा सन्तु मयं पवित्रान्ति पुनः जलस्नानं समर्पयामि नमः। ओम पवित्रतां जलस्नानं ओम पवित्रं तां दीर्घोतस्मान् शक्ति कल्याणतां दीर्घातै पूर्वं दधिस्नानं समर्पयामि नमः। ओम दधिक्राणो कारिखं जिनसपिताज्ञा सुरभिनो मुखा खर्पण आयि गोंखितारिकत दधिस्नानं समर्पयामि। दधिस्नान्ते पुनः जलस्नानं समर्पयामि नमः। गोदावरी साम एतोस्मानं स शरीरे गोदावरी नद्ये आवायामि पुनः प्रक्षेप तत्रादु पुनः गतस्नानं समर्पयामि नमः। ओम गतं मिमिक्षे गतं श्रेयो निगते सिद्धो गतं सिदाम अनुपदमावाम दस्वाहा गतं रखव्यव्यं घटस्नानं समर्पयामि नमः। घटस्नानान्ते पुनः जलं प्रक्षेप फिर जल से स्नान कराइए। क्षिप्तायां पूर्ता उज्जैन नगरीं स्थापयामि पयतोस्मानं क्षिप्ता स्नानं समर्पयामि नमः। पुनः समर्पयामि नमः। तत्रादु मधुस्नानं समर्पयामि नमः। शहर से ओम मधुवातायतायते मधुक्षरन्तु सिन्धव माधवीर सन्तो भदे माधव नत्ता मोतो खसो मधुमत् पार्थिव गोम रजा मधुद्योस्त पिता मधुमाम्नो मन्मद्वासः पुनः पूर्वयतोस्मानं यमुना नदी स्नानं समर्पयामि नमः। यमुनै च मातारं पूर्णत्वं परिपूर्णया सर्वे समुद्रां सातीतं गानं च परिगृहीतां तत्रादु पुनः स्नानं समर्पयामि नमः। शर्करा स्नानं समर्पयामि नमः। एकित्वां सा एकोसां पुरुषां यतोस्मानं सा एकित्वां पूर्वादीरोतोस्मानं सैकस्तां पूर्वास्मिन् सकरास्थानं स्मरामि पुनः जलस्नानं समर्पयामि नमः। जलस्नानात् पूर्वायतोस्मानं सा गोमत्यं गोमत्यं पूर्वायतोस्मानं तुभ्यम् इति गोमती स्नानं समर्पयामि नमः। तत्तदु पंचामृत स्नानं समर्पयामि नमः। एक चम्मच में दूध दही घी शहद शक्कर लेकर के उससे स्नान कराए। ओम पंचद्या सरस्वती मप्यंति स्रोतसा सरस्वती तो पंचदासो देशे भवसता पंचम स्नानं समर्पयामि नमः। तादु पंचामतेन सां पयोदधि गतं चैरं दुच सकायरं पंचामृतं स्नानं पंचान्ते पंचद्या सरस्वती पंचस्नानं समर्पयामि नमः। पुनः जलस्नानं सप्त समुद्रे परित्यज्य स्नानं समर्पयामि नमः। अच्छी तरह से स्नान करवाते। सप्तसमिदन्ता पूर्वतो सा इंद्रसा पूर्वसा समत्ता ब्रह्मांड रूपेण स्नानं कुर्यात्। तत्रादु पुनः वस्त्रेण परिपृच्छयामि नमः। वस्त्र से इनको पहुंच लीजिए। दीर्घोतां गुरुत्वं साक्षात् स्वरूपम् आवायामि स्थापयामि नमः। तत्रादु आवाहनं समर्पयामि पुष्पेण पुष्पास्तं समर्पयामि नमः। पुष्पास्तं समर्पयामि नमः। पुष्पास्मितां तां कुमायतोस्मानं सा जलस्नानान्ते सा देवो एतोस्मानं सा चरणारविन्देन दक्षिणपदे ब्राह्मणाय दक्षिणपदेन एतोस्मानं गंगे च यमुने च सरस्वती गंगा दक्षिणे पदे सर्वे समुद्रा सरस्तीर्थानि जलना आयान्तु मम शान्तं ब्राह्मणाय दक्षिणे पदे तां ब्राह्मणान्ते दक्षिण अंगुष्ठमात्रेण सप्त समुद्रां सर्वतीर्थानि सर्वदेवोऽयम् आवाहयामि स्थापयामि नमः। तत्रादु कुङ्कुमेन तिलकं कृत्वा ओम कुंकुमेन शास्त्रेन्द्रो दसवाः सपूखा विश्वेदा संसारक्षो अरिष्टनेमिः स्म बृहस्पति धातु कुंकुमेन कुंकुम तिलकं कृत्वा अक्षतं समर्पयामि नमः। ओम अक्षन्नमयि मन्दहर्या मधुगतः सोखत सुभानो विप्रान् विषयामतिजाक्षं समर्पयामि नमः। अक्षतान्ते पुष्पं समर्पयामि नमः। सुमाल्यानि सुगन्धिनि मालत्यादि मया तन् पूजार्थं पुष्पाणि पुष्पं समर्पयामि नमः। पुष्पान्ते दीपं समर्पयामि नमः। दीपान्ते धूपं समर्पयामि नमः। धूपान्ते नैवेद्यं समर्पयामि नमः। जलं प्रक्षेपः ओम नाभ्या आसीदन्तर्गुंशीष्णोर्द्योः समर्थभ्यां भूमिदश श्रोत्रान्तालोकाम् अकृपन्न प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा भक्ष्यभोजि लेज्या धेनुमुद्रां प्राणमुद्रां प्रदर्शय तथादो निवेद्यान्ते दक्षिणां समर्पयामि नमः। हिरण्यगर्भगर्भस्थं हें बीजासो अनन्त पुण्यफलदा शान्तिं प्रच मे दक्षिणां समर्पयामि नमः। दक्षिणान्ते पुनः प्रदक्षिणां समर्पयामि नमः। यानि कानि च पापानि निर्ज्ञाता ज्ञातानि च तानि संप्रक्षणा पदे पदे पापोऽहं पापकर्माहं पापात्मां पापसंभव त्राहि मां पुण्डरीकाक्ष शरपाप तां शरपाप विनिमुक्ताय तां पूर्वाय तो स्वानं पुष्पं समर्पयामि न पृच्छयामि। गुरु अनुपस्थिताय तां खड्गेन स्थापयामि नमः। जलस्नानं कुर्यात् खड्गेन तां पाद पद्म युगल तां गुरु अनुपस्थित रूपेण तां गुरु रूपेण। पादयुगलं स्थापयामि न जलं प्रक्षेपः गंगा स्नानं समर्पयामि यमुना स्नानं समर्पयामि गोदावरी स्नानं समर्पयामि क्षिप्ता स्नानं समर्पयामि गोमती स्नानं समर्पयामि शिव स्थापयामि न तत्रादौ पुनः एतोस्मान् समस्त पाप ताप त्रयदोष निवारणार्थम त्रिदोष निवारणार्थम पूर्वजन्मदोष निवारणार्थम बीजन्मदोष निवारणार्थम ताप आपतोद्यम समर्पयेत ताम खड्गेन ताम बीलपत्रं समर्पयामि नमः। दर्शनम बीलपत्रस्य स्पर्शम पापनाशनम घोर पाप संहारम एक बीलपत्र स्वार्पणम त्रिदलम त्रिणाकारम त्रिनेत्रम त्रादम त्रिजनम पाप संहारम एक बीलपत्र स्वार्पणम काशीवास निवासिनम काल भैरव पूजनम कोटि कन्या महादानम एक बीलपत्र स्वार्पणम पापोहम पापात्मां पापतां प्रापयेत शर्वपाप विनिर्मुक्त एक बीलपत्र स्वार्पणम ताम पूर्वजन्म कथा दोष सर्वदोष निवारणम पूर्णतां परिपूर्णत्वं बीलपत्र समर्पयामि नमः। बीलपत्रान्तेषां प्रार्थिता पूर्वायतो स्वानं शक्ति कल्याणतां दिवस्यां तो स्वानं सातुभ्यम् इदमचिदं भोजोति पूर्णात् परा पूर्णमदेव तुभ्यं समस्त शरीरे तां पूर्णतुभ्यं समर्पयेत ताम् एतो स्वानं शक्ति कल्याणतां समस्त देव देवेषु चैतन्यं परिपूर्णा अथो स्वानं स साक्षात् गुरुं तत्रादौ माल्यार्पणं समर्पयामि नमः। माल्ये माले महामाये सर्वशक्ति स्वरूपिणी चतुर्वर्ग स्थित में श्री दाम भवा पूर्ण समस्त उपस्थित शिष्य रूपेण माल्यार्पणं समर्पयामि नमः। तत्रादौ माल्यार्पणान्ते तं प्रार्थयेत। प्रार्थना करिए हाथ जोड़ के आप सब। जीव देहो ये देव प्राण चैतन्य रूपेण ताम पूर्वाय तो स्वानं समस्त शरीर मन प्राण चक्षु श्रोत्र घ्राण जिह्वा ताम गुरु अनुपस्थित रूपेण त्वाम मूर्ति पूर्ण प्राणतिष्ठा व्यायाम कुर्यात् समस्त देवेभ्यो आचार्य देवभ्यो अतिदेवभ्यो समस्त देव देवेभ्यो इंद्र अग्नि वरुण यम कुबेर नैत्य ब्रह्मा विष्णु रुद्र समस्त देवताभ्यो तम आवाहयामि स्थापयामि नमः। बीलपत्रं समर्पयामि नमः। बीलपत्रान्तेषां एतो स्वानं स शरीरे सप्ता पूर्वायतो स्वानं स तुभ्यं समर्पयामि नमः। मम सिद्धासम संयुक्तं समस्त ऋषि मुनि वशिष्ठ विश्वामित्र गर्ग अत्रि कणाद पुलस्त्य ब्रह्मां समस्त षोडश गुरूणाम् आवायामि या गच्छ यह तिष्ठ प्रसन्नो भव। मम समस्त शिष्यण उपस्थित शिष्यणां समस्त पाप ताप भौतिक आध्यात्मिक ताप त्रय दोष निवारणार्थं सर्वविधि प्रसादं धर्म अर्थ काम मोक्ष पुरुषार्थ चतुष्प्राप्ताय एतस्मानं पूर्ण जीवन पर्यन्तं गुरु शरणारविन्दे गुरु सेवां कुर्यात् यह संकल्पं कुर्यात् तां ताप एतस्मानं स मम मन वचन कर्मणां पूर्णतं गुरु तापत्रय निवारणार्थं गुरु आज्ञां परिपालयन्ति तां पूर्णत्व प्राप्ता निमित्तं तां प्रार्थयेतः। अपने जीवन के समस्त पाप ताप दोष दुख दारिद्र्य कष्ट निवारण के लिए और पूर्ण सिद्धि प्राप्त करने के लिए मैं अपने मन वचन कर्म से गुरु की पूजा करता हुआ जीवन पर्यंत उनकी आज्ञा पालन करता हुआ म विदग्ध पूर्वताम गुरु पूजा ताम सिद्धासम पूजन तभ्यम समर्पयेत। आज के बाद गुरुत्वं सदैवं भवन्तापनित्यं सर्वं विदित्वं परिपूर्णरूपं सर्वोपचारं परिपूर्णरूपं गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव पूर्णं सदा पूर्णमदेव नित्यं पापत्रयं दोषनिवारणाय रुद्रस्वरूपं रौद्रस्वरूपं गुरुत्वं शरण्यं त्वमेव माता ज्ञानाय रूपं ज्ञानस्वरूपं चैतन्यरूपं चैतन्यदेवं वेदस्वरूपं ज्ञानस्वरूपं गुरुत्वं शरण्यं त्वमेव माता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या। क्षीरोदधि त्वां परिपालयन्ति परिपूर्णदेहं सदाहं सदैवं विष्णुस्वरूपं लक्ष्मीश्च युक्तं गुरुत्वं शरण्यं त्वमेव माता त्वमेव त्वमेव। न जानामि मात्रं न जानामि पित्रं कुलं न जानामि गात्रं न जानामि नाम्ने न जानामि कार्यं एको हि कार्यं गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव विद्या द्रविणं त्वमेव अनेकतापम् असत्यम् अदेवं मम देहदेहं सदाहं पवित्रं न कुर्यात् सदा न देवं स्वरूपं त्वमेवं शरण्यं गुरुत्वं शरण्यं त्वमेव न तातो न माता न बन्धुर्न भ्राता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न वित्तं न वृत्तिर्ममेवं त्वमेवं शरण्यं गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव स्पर्शयामि मम देह शुद्धं न वचनं न ज्ञानं न कुर्या अशुद्धं देहं आक्यावं समर्पं त्वमेवं त्वमेवं गुरुत्वं समर्पं त्वमेव माता च पिता त्वमेव अहं पापरूपम् असत्यस्वरूपम् असत्यम् अज्ञानम् अदेवम् अनित्यम् सदाहं पापत्रयपापलिप्तं केवो हि मात्र गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव न जानामि गुरुत्वं न जानामि त्वं दे न जानामि देवं न जानामि ध्यानं न जानामि पूजां न अर्चं अर्धं त्वमेवं हि पूजा गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव बन्धु अनेकरोगं पूर्वं कतेन पूर्वं जन्मा सवितं सदैवं न जानामि किं कुर्यात् तं तमेवं एको हि कार्यं गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव बन्धु मम मूढबुद्धिम् अज्ञानरूपं न जानामि त्वमेवं ज्ञानस्वरूपं त्वं सूर्यरूपम् अहम् अन्धकारं। त्वमेवं शरण्यं त्वमेवं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव बन्धु जरारोगयुक्तं महाक्षीणदीनं सदा जाडेवगतं विपत्ति प्रविष्टं सदाहं भजामि सदाहं स्मरामि एको हि रूपं गुरुत्वं शरण्यं त्वमेव माता मम ज्ञान देहि मम ध्यान देहं मम प्राण देहं मम चिन्त्य देहं मम पूर्ण देहं पूर्णत्व देहं त्वमेवं स्मरामि गुरुत्वं शरण्यं त्वमेव माता मम मलिन देहं समर्पयामि नैवं मम प्राण अनित्यं समर्पयामि नैवं मम शरीरम् अशुद्धम् अज्ञानं न समर्पयामि गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव मम अश्रु अर्घ्यं त्वमेवं चरण्यं अश्रुपातेन पूर्णं पवित्रं त्वं जानामि नाथं किं कर्तव्यरूपं एको हि कार्यं गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव पूजा ध्यानं त्वमेवं ज्ञानं त्वमेवं प्राणं त्वमेवं त्वमेव कार्यं आज्ञां स्वरूपं परिपालयन्ति गुरुत्वं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सदाहं अनित्यं जरारोगयुक्तं पापो हि पापं पापत्वमूर्ति अज्ञानरूपं अनित्यस्वरूपं किं रूपदेहं सदाहं स्मरामि त्वमेव माता अहं दुःखस्वरूपं पापस्वरूपं अज्ञानरूपं अज्ञानदेवं न देवं न देहं न प्राणं समर्पं एको हि कार्यं तमेवं शरण्यं त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या समस्त रूपेण मम अज्ञान अंधकार मम शरीरे अपवित्रं न समर्पयामि मम प्राणं च नित्यं न समर्पयामि असत्यं स्वरूपं न समर्पयामि मम प्राणम् असत्यं न समर्पयामि मम देहम् असत्यं न समर्पयामि मम जिह्वां दग्धं न समर्पयामि नेत्रोद्भवाम् अस्पृश्यं न समर्पयामि मस्तके सां कुतर्कं न समर्पयामि मम समस्त शरीरे अज्ञान अंधकार रूपं न समर्पयामि समस्त शरीरं त्वां पाप ताप युक्तं न समर्पयामि। त्वां पादयुगं पवित्रं ताम् एतस्वानं मम शरीरे अपवित्रं न समर्पयामि। न कुर्यात् न कारणं न ज्ञानं न ध्यानं न पूजा न चैवम् एको हि मात्र शुद्ध पवित्र मम अश्रु त्वां चरणे समर्पयामि। अश्रुपातेन त्वां नेत्रोषां शुद्ध त्वां चरणविन्दे प्रक्षापं त्वं ब्रह्मरूपं विष्णुस्वरूपं रुद्रस्वरूपं आत्मस्वरूपं ज्ञानस्वरूपं मम ज्ञाननेत्रं जागृयामि, आत्मचक्षु जागृयामि, प्राणनेत्रं जागृयामि। त्वां चरणारविन्दे एतस्वानं पूर्णरूपेण विसृजयेत। मम पूर्वजन्मकृतदोष इह जन्मकृतदोष समस्त दोष परिहारार्थं मम एको हि कार्य समस्तं त्वां कार्ये आज्ञां परिपालयन्ति। मम समस्त शरीरे त्वां चरणारविन्दे प्रक्षेपयामि। त्वां देवो देवोत्तमानां समस्त ब्रह्मरूपेण ब्रह्मात्माम् अदित्न निखिलेश्वरानन्दान्तं समस्त शुद्ध पवित्र त्वां कर्तव्य एतोस्मानं मम ज्ञानदानाय सेवा कार्यं पवित्रम् एतोस्मानं त्वां चरणे तां भव जन्म जन्म समस्तां पाप रूपेण समर्पयामि। त्वां परिपाल्य पुण्यस्वरूपं त्वां ज्ञाननेत्रं करुणारविन्देन करुणनेत्ररूपेण त्वां मम समस्तशरीरं शुद्धं परिशुद्धं परितां पापं परित्यजेत। तां शुद्ध रूपेण एतस्वानम् एको हि कार्य ज्ञानो हि ज्ञान स ज्ञानं स चिन्त्यं विचिन्त्यम् अतोस्वानं स समस्त तर्क कुतर्क ज्ञान अज्ञान अंधकार त्वां प्रतिज्ञा त्वां रूपेण परित्यजं पूर्वा सा पुष्परूपेण अहं त्वां चरणारविन्दयुगेण समर्पयामि नमः। तां पुनः जलं प्रक्षेपः, जल लेकर के छोड़ दीजिए। त्वां प्रत्यान्ति पादौ आरातिक्यं समर्पयामि नमः।